오 oh. नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ఓం శ్రీం హ్రీం సరస్వత్యై శ్రీ గురుభ్యో ఎవ్రీవన్ అండ్ వెల్కమ్ సెషన్ ఆఫ్ గీతాయోగ ఇవ్వరు पॉइंट मूर ईद लेट अस लर्न टिल वन पॉइंट बिटवीन वन पॉइंट थ्री लेट अस बिगिन ये शाम ये शाम अर्थे अर्थे कांक्षितम कांक्षितम नह नह राज्यम राज्यम भोगाहा

राज्यं भोगा सुखानि च त इमेऽवस्थितायुद्धे प्राणान् त्यक्त्वा धनानि च येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च त इमेऽवस्थिता युद्धे प्राणान् त्यक्त्वा ಲೈಲ್ಸನ್ ಫಾರ್ ಹೂಮ್ ಬಿಫೋರ್ ನಾವು ಯಾರಿಗಾಗಿ ಅಪೇಕ್ಷಿಸುತ್ತೇವೆಯೋ ಅವರೇ ನಮ್ಮ ಮುಂದೆ ಯುದ್ಧಕ್ಕೆ ನಿಂತಾಗ ರಾಜ್ಯ ಸಂತೋಷಗಳು ಅಥವಾ ಜೀವನವೇ

पिता महाहा पिता महाहा मातुलाहा मातुलाहा श्वशुराहा श्वशुराहा पाउत्राहा पाउत्राहा श्यालाहा श्यालाहा तथा तथा आचार्याः पितरः पुत्रास् आचार्याः पितरः पुत्रास् तथैव च पितामहा तथैव च पितामहा मातुलाः पौत्राः मातुलाः श्वशुराः पौत्राः श्याला संबन्धिनस्तथा श्याला संबन्धिनस्तथा आचार्याः पितरस्पुत्रास् तथैव च पितामहा आचार्या पितरः पुत्रास् तथैव च पितामह मातुला श्वशुराः पौत्राः श्यालासम्बन्धिनस्तथा मातुला श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा आचार्याः पितरः पुत्रास्तथैव च पितामहः मातुला श्वशुरा पौत्र श्याला संबंधीन आचार्य पितर पुत्राः तथा च पिता मातुलाशुरा पौत्र श्याला संबंधीन तथा ఫర్స్దర్స్ మెటర్నల్ అంకల్స్ ఇన్ లాంగ్స్ మెన్ స్టేకింగ్ దేర్ లైఫ్ గురు తగ అజ్జ తా సహోదరీ మళ్ళు ಸೋದರಮಾವ ಮತ್ತು ಇತರ ಬಂಧುಗಳು ಇಲ್ಲಿ ಇದ್ದಾರೆ ಮತ್ತು ತಮ್ಮ ಪ್ರಾಣ ಮತ್ತು ಸಂಪತ್ತನ್ನು ಪಣಕ್ಕಿಟ್ಟಿದ್ದಾರೆ

नु नु मही मही कृते कृते एतान नहंतुमिच्छामि एतान नहंतुमिच्छामि ज्ञातोपि मधुसूदना ज्ञातोपि मधुसूदना आपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतो किं नु महीकृते हेतो किं नु महीकृते एतान्नहन्तुमिच्छामि घ्नतोऽपि मधुसूदन एतान्न हन्तुमिच्छामि घ्नतोपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि हे त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते एतान्नहन्तुमिच्छा घ्नतोपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं कृते एतान्न हन्तुमिच्छामि घ्नतोपि मधुसूदन अपि थ्री वर्ल्ड ಮಧುಸೂದನೇ ಮೂರು ಲೋಕಗಳ ಮೇಲೆ ಪ್ರಭುತ್ವಕ್ಕಾಗಿ ನನ್ನನ್ನು ಕೊಂದರೂ ಇವರನ್ನು ನಾನು ಕೊಲ್ಲಲು ಬಯಸುವುದಿಲ್ಲ ಇನ್ನು ಕೇವಲ ಭೂಮಿಯ ಸಲುವಾಗಿ ಅವರನ್ನು ಕೊಲ್ಲುತ್ತೇನೆಯೇ ಇಲ್ಲಿ ಮಧುಸೂದನ ಎಂದರೆ ಮಧುರಾಕ್ಷಸನನ್ನು ಕೊಂದವನು ಶ್ರೀಕೃಷ್ಣ ಎಂದು असोमां सद्गम तमसोम ज्योतिर्गमय मृत्योर्मा अमृत गमय ओम शांति शांति मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु